वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां सर्वेभ्यः भवद्भ्यः हार्दं स्वागतं ब्रूमः। मम नाम जे रामकृष्णः इति तिरुपतिस्थ राष्ट्रीय संस्कृत विद्यापीठस्य व्याकरणविभागे आचार्योऽस्मि। सम्प्रति लघुशब्देन्दुशेखरे स्त्रीप्रत्यय अवीभाव प्रकरणं समाश्रित्य यत् दशमं पत्रं प्रवर्तते तत्र स्त्रीप्रत्यय प्रकरणे उदीचा मातस्थाने यकपूर्वायाः इति सूत्रार्थम् अधिकृत्य विचारयिष्यते अद्यतने पाठे। अस्य पाठस्य मुख्याः अंशाः सन्ति यथा प्रस्तावना, उपोद्घातः, उदीचा मातस्थाने यकपूर्वायाः इति सूत्रस्य लघु व्याख्यानं, विधौ परिभाषोपतिष्ठते नानुवादे इति परिभाषायाः निराकरणं, प्रतिपदोक्तस्त्रीप्रत्ययग्रहणम् इति प्रकृतसूत्रे नियमाभावः, अन्ते पाठस्य सारः इत्येते अंशाः अस्मिन् पाठे प्राधान्यं वहन्ति। अतीतः पाठः न यासयोः इति सूत्रार्थसम्बद्धः। तत्र सन्निपातलक्षणो विधिरनिमित्तं तद्विघातस्य इति परिभाषामाश्रित्य कश्चन दोषः उद्भावितः, किन्तु अस्मादेव नयासयोरिति निर्देशात् परिभाषायाः अनित्यत्वं बोधितं। तद्विचारः तत्र विस्तरेण कृतः। एवं स्थिते पञ्चमूर्तिकः इति रूपं न सिद्ध्येत् इति काचन शङ्का। सिद्धान्ते तु तस्य रूपस्य अनभिधानमेव इति समाधानं। ततः परम् एतत् सूत्रसम्बद्धतया त्यकनश्च निषेधः, आशिषिवुनश्च न, उत्तरपदलोपे च, क्षिपकादीनां च, सूतका पुत्रिका वृन्दारकाणां वेति वाच्यं, वर्तका शकुनौ प्राचाम् इति षण्णां वार्तिकानाम् अर्थविचारश्च कृतः। अन्ते पाठस्य सारोऽपि तत्र निरूपितः। सम्प्रति अद्यतने पाठे उदीचा मातस्थाने यकपूर्वायाः इति सूत्रस्य लघु व्याख्यानं क्रियते आदौ। ततः विधौ परिभाषोपतिष्ठते नानुवादे इति प्राचीनसम्मता परिभाषा प्रस्तुता। नागेशोपाध्यायसिद्धान्तानुसारेण तु सा परिभाषा नाङ्गीक्रियते। ततः अस्मिन् सूत्रे उदीचा मातस्थाने यकपूर्वायाः इति सूत्रे आतः इति पदं केवलं स्पष्टार्थमेव इति निरूपणं। ततः अत्र स्त्री शब्देन प्रतिपदोक्तस्त्रीप्रत्ययस्यैव ग्रहणम् इति नास्ति नियमः। ततः धात्वन्तयकोऽस्ति नित्यम् इति वार्तिकार्थविचारः। अन्ते पाठस्य सारः इत्येते अंशाः अत्र निरूपयिष्यन्ते। सम्प्रति उदीचा मातस्थाने यकपूर्वायाः इति सूत्रस्य लघु व्याख्यानं क्रियते। अष्टाध्याय्यां सप्तमे अध्याये तृतीयस्मिन् पादे षट्चत्वारिंशत्तमं सूत्रमिदं भवति उदीचा मातः स्थाने यकपूर्वायाः इति। उदीचाम् आतः स्थाने यकपूर्वायाः इति पदविभागः चतुष्पदं सूत्रमिदम्। अत्र यकपूर्वायाः इत्यत्र यश्च कश्च यकौ यकौ पूर्वौ यस्याः सा यकपूर्वायाः इति
द्वन्द्वगर्भितबहुव्रीहि समासः। अस्मिन् सूत्रे प्रत्ययस्थात् कात् पूर्वस्यात् इदाप्यसुपः इति सूत्रात् इत् इति पदमनुवर्तते। एवं न यासयोः इत्यस्मात् सूत्रात् न इति च पदम् अनुवर्तते। तथा च यकपूर्वस्य स्त्रीप्रत्ययाकारस्य स्थाने जातस्य अकारस्य कात् पूर्वस्य उदीचामते इत्वं न इति सूत्रार्थः। तत्र फलितार्थकथनम् इद्वा स्यात्, नाम उदीचामते इत्वं न भवति इत्युक्ते प्राचामते भवति। एतावता किं जातम्, अनेन सूत्रेण विधीयमानस्य इत्वस्य वैकल्पिकत्वं फलितं। निषेधस्य विकल्पः इत्युक्ते विधिविकल्पे पर्यवसानं भवति। अत एव दीक्षितमहाशयैः सिद्धान्तकौमुद्याम् इद्वा स्यात् इत्युक्तं। नाम इत् वा न स्यात्, उदीचामते इत् न भवति इत्युक्ते प्राचामतेत् भवति इति हेतोः फलितार्थकथनमिदं भवति इत् वा स्यात् इति। उदाहरणम् आर्यका आर्यिका। अत्र अकारान्तः पुंलिङ्गः आर्य इति शब्दः। तस्मात् अदन्तत्वं समाश्रित्य अजाद्यतष्टाप् इति सूत्रेण टाप् प्रत्ययः क्रियते। टकारपकारे ऋणबन्धलोपे आर्य आ सवर्णदीर्घे कृते आर्या इति। ततः स्वार्थे कप्रत्ययः क्रियते। आर्या क केणः इति सूत्रेण आकारस्य दीर्घस्य ह्रस्वे कृते आर्यक। ततः परम् आप् नाम टाप् प्रत्ययः क्रियते। आर्यक आ इति स्थिते अत्र वस्तुतः प्रत्ययस्थात् कात् पूर्वस्यात् इदाप्यसुपः इति सूत्रानुसारेण नित्यम् इत्वं प्राप्तम्। किन्तु उदीचामातस्थाने यकपूर्वायाः इति सूत्रानुसारेण अस्य इत्वस्य विकल्पतया प्रवृत्त्या आर्यिका तदभावे तु आर्यका इति। अत्र यकपूर्वस्य इत्युक्तम्। यकपूर्वस्य स्त्रीप्रत्यय आकारस्य स्थाने जातस्य अकारस्य। इदानीमत्र किं जातं, टाप् प्रत्ययः आर्यशब्दात् कृतः, सवर्णदीर्घे कृते आर्या इति जातम्। इदानीं स्त्रीप्रत्यय आकारस्य स्थाने अकारः विहितः केणः इति। अनेन सूत्रेण विकल्पेन इत्वे आर्यिका तद्भावपक्षे आर्यकः। एवमेव चटकका चटकिका। चटक इति प्रातिपदिकं, पूर्वोक्तया रीत्या टाप् प्रत्ययः, टकारपकरणबन्धलोपे सवर्णदीर्घे चटका इति भवति। तत्र स्वार्थे का प्रत्ययः चटका का केणः ह्रस्वे कृते चटकक। ततः पुनः समुदायात् टाप्। अत्रापि कात् पूर्वत्वं समाश्रित्य अनेन सूत्रेण विकल्पतया इत्वं विधीयते। तेन चटकिका इत्वाभावपक्षे चटकक। आर्यका आर्यिका इत्यत्र यकारः पूर्वं वर्तते ह्रस्व अकारात् प्राक्। चटकक इत्यत्र किं जातं, ह्रस्वनम् आतः स्थाने जातः यः ह्रस्वः अकारः तस्मात् पूर्वं ककारः वर्तते इति हेतोः प्रकृतसूत्रेण उदीचामातस्थानिकपूर्वाय इति सूत्रेण अत्र इत्वविकल्पेन इत्वनिषेधे चटकक तदभावे चटकिका इत्येवं रीत्या अत्र रूपद्वयं सिद्ध्यति। अत्र प्रश्नः, उदीचाम् आतः स्थाने यकपूर्वायाः इति सूत्रे आतः इति पदं वर्तते। इदं च पदं षष्ठ्यन्तम्। तथा च इको यणचि इत्यादिषु सूत्रेषु इकः इत्यादीनि यानि षष्ठ्यन्तानि पदानि सन्ति तत्र
षष्ठी स्थाने योगा इति सूत्रानुसारेण इकः स्थाने यण् स्यात् इत्यावृत्य तत्र षष्ठ्यन्तम् इत्यर्थः लभ्यते। इदानीम् आतः इति यदा षष्ठ्यन्तं वर्तते यथा इको यणचि इत्यत्र इका इति षष्ठ्यन्तमिति हेतोः षष्ठीस्थानिकसूत्रानुसारेण स्थाने इत्यर्थः लभ्यते। एवम् अस्मिन्नपि सूत्रे आतः इति षष्ठ्यन्तं तेन तत्परिभाषानुसारेण नाम षष्ठी स्थानयोग इति परिभाषानुसारेण स्थाने इत्यर्थः लभ्यते। आतः स्थाने इत्यर्थः परिभाषया लभ्यते स्थाने इत्यर्थः। एवं सिद्धे सति पुनः अस्मिन् सूत्रे स्थाने इति पदस्य का वा आवश्यकता इति प्रश्नः। समाधानमुक्तम्। अनूद्यमानविशेषणेषु षष्ठी स्थाने योगा इति परिभाषा नोपतिष्ठते इति ज्ञापयितुम्। भवतः प्रश्नः समीचीनः, किन्तु अनूद्यमानानि यानि विशेषणानि सन्ति तत्र स्थाने योगा इति नोपतिष्ठते इति ज्ञाप्यते। अत एव वृद्धसंज्ञाविधायके सूत्रे इको गुणवृद्धि इति न प्रवर्तते। तत्र तद्धितप्रकरणे वृद्धसंज्ञाविधायकं सूत्रं वर्तते वृद्धिर्यस्याचामादिस्तद्वृद्धम्। यस्य प्रातिपदिकस्य अचां मध्ये आदिः अच् वृद्धिवर्णकः भवति, नाम आदिः वर्णः वृद्धिसंज्ञकः भवति चेत् तस्य प्रातिपदिकस्य वृद्धम् इति संज्ञा इति। अत्र वृद्धिर्यस्याचामादिस्तद्वृद्धम् इति वृद्धसंज्ञाविधायके अस्मिन् सूत्रे यद्यपि वृद्धि इति पदं श्रूयते, जागृते श्रूयते, वृद्धिर्यस्याचामादिस्तद्वृद्धम् इति वृद्धि इति पदं श्रूयते, किन्तु इदञ्च अनूद्यमानं विशेषणम्। अतः तत्र इको गुणवृद्धि इति सूत्रं न प्रवर्तते। अत एव शालीयः मालीयः इत्यादौ वृद्धाच्छः इति सूत्रेण छ प्रत्ययः सिद्ध्यति। अन्यथा किं स्यात्, शाला इत्यत्र यः आकारः वर्तते अयम् आकारः न केनचित् सूत्रेण विहितः, नाम शकारोत्तरवर्ती आकारः न केनचित् सूत्रेण विहितः, स्वतः वर्तते इति हेतोः अत्र कदाचित् छ प्रत्ययो न स्यात्। किन्तु अस्माभिः किमुक्तम्, अनूद्यमानविशेषणेषु इको गुणवृद्धि इति परिभाषा न प्रवर्तते इत्युक्तत्वादेव अत्र छ प्रत्ययः सिद्ध्यति। यदि तत्र इक् परिभाषा प्रवर्तेत तर्हि उदाहरणार्थम् उपगोः अपत्यम् इति वर्तते। उपगु इति प्रातिपदिकं, तस्मात् अपत्यार्थे तस्यापत्यमिति सूत्रेण अण् प्रत्यये कृते उपगु अ। तद्धिते श्वचामादि सूत्रेण उकारस्य ऊर्ध्वे औकारः औपगु अ। ओर् गुणः इति सूत्रेण अन्त्यस्य उकारस्य गुणे औपगो अ एचोयवादेशे कृते औपगवः इति सिद्ध्यति। इदानीम् औपगवस्य इदम् इत्यस्मिन्नर्थे औपगव इत्यस्मात् वृद्धाच्छ इति सूत्रेण छ प्रत्यये कृते सति आयनेयी नीयः पडगजघां प्रत्ययादीनाम् इति सूत्रेण छस्य स्थाने ई आदेश कृते औपगव ईय यस्येति चकारलोपे औपगवु ईय औपगवीय सुप्रत्यय अमादेशे पूर्वे च औपगवीयम् इति सिद्ध्यति। अत्र पुनरपि सूक्ष्मतया आलोच्यत। अत्र कस्मात् प्रातिपदिकात् छ प्रत्ययो विहितः, औपगव इत्यस्मात्। अत्र श्रूयमाणः औकारः कीदृशः वर्तते इत्युक्ते वृद्धिर्यस्याचामादिस्तद्वृद्धम् तत्र उकारस्य स्थाने अयम् औकारः जातः इति हेतोः, नाम केनचित् सूत्रेण विहितः, केन सूत्रेण तद्धिते श्वचामादि इति सूत्रेण। अतः एतादृशस्थले एव छ प्रत्ययः स्यात्, यत्र तु केनापि सूत्रेण
वृद्धिवर्णः न विहितः यथा शाला माला इत्यत्र शकारोत्तरवर्ती आकारः मकारोत्तरवर्ती आकारो वा न केनापि सूत्रेण विहित इति हेतोः अत्र वृद्धिर्यस्याचामादि सद्वृद्धमिति सूत्रेण वृद्धसंज्ञायाः अभावे च प्रत्ययः न स्यात् तदेव अत्र उच्यते शालाशब्दे आकारस्य इक् स्थानिकत्वाभावेन वृद्धाचैतसूत्रेण च प्रत्ययः न स्यात् इत्येवं रीत्या तत्र सार्थक्यमुक्तम् अतः अत्र भवदुक्तरीत्या आतः इति यदा षष्ठ्यन्तं भवति यस्मिन् सूत्रे षष्ठीस्थानयुगे इति परिभाषा एव स्थाने इत्यर्थः लभ्यते खलु पुनः स्थाने ग्रहणं किमर्थम् इत्युक्ते अनूद्यमानविशेषणेषु षष्ठीस्थानयुगे इत्यादिकं न प्रवर्तते इति सूचयितुमिदम् इति एतावता सूत्रस्य लघुव्याख्यानं सम्पन्नम् अत्र शेखरकाराः कथमभिप्रयन्ति इति परिशीलयामः उदीचां यकपूर्वत्वञ्च अव्यवहितमेव एवं प्रत्ययस्थात् इति सूत्रे कात्पूर्वत्वमपि उदात्तस्वरितयोः इत्यादाविव इति अत्र उदीचामातस्थानिकपूर्वायाः इति सूत्रसम्बद्धतया शेखरकाराणां पङ्क्तयः एतासां पङ्क्तीनाम् अर्थः विवरिष्यते प्रत्ययस्थात् कात् पूर्वस्यात् इदाप्यसुपः इति सूत्रे कात् पूर्वस्य इति यद्वर्तते अव्यवहितपूर्वस्यैव इति तत्र उक्तम् एवमेव अत्रापि सूत्रे यकपूर्वायाः इत्यत्र यकपूर्वकत्वम् इति यद्वर्तते तदपि अव्यवहितमेव नाम आतः स्थाने यः अकारः तस्य यकारपूर्वकस्य अथवा ककारपूर्वकस्य यद्वर्तते अव्यवहितपूर्वत्वम् अत्र स्वीक्रियते कुतः इत्युक्ते तस्मिन्निति निर्दिष्टे पूर्वस्य इति परिभाषया अयम् अव्यवहितपूर्वरूपः अर्थः लभ्यते कथं सप्तमी निर्देशेन विधीयमानं कार्यं वर्णान्तरेण अव्यवहितस्य बोध्यम् इत्युक्तत्वात् एवं स्थिते अनुवादेपि परिभाषा प्रवर्तते प्राचीनैः किमुक्तं विधौ परिभाषा उपतिष्ठते नानुवादे इति किन्तु अनुवादेपि परिभाषा प्रवर्तते एव अत्र दृष्टान्तः दत्तः यथा उदात्तस्वरितयोर्यणस्वरितोऽनुदात्तस्य इति सूत्रम् नाम उदात्तस्थाने स्वरितस्थाने च यः यण् ततः परस्य अनुदात्तस्य स्वरितः इत्यर्थः अत्र अनूद्यमान यण् विशेषणं भवति उदात्तस्वरितयोः इति नाम कीदृशस्य यणः स्वरितः भवति इति चेत् अनूद्यमान यण् विशेषणं उदात्तस्वरितयोः इति उदात्तस्थाने स्वरितस्थाने च यो यण् ततः परस्य अनुदात्तस्य स्वरितः इत्युक्ते अनूद्यमान यण् विशेषणमिदम् उदात्तस्वरितयोरिति तत्र षष्ठीस्थानयोग इति परिभाषायाः प्रवृत्तिः दृश्यते स्पष्टं वर्तते सूत्रं पश्यन्तु उदात्तस्वरितयो यणस्वरितोऽनुदात्तस्य इत्यत्र अनुदात्तस्य इति षष्ठ्यन्तम् अतः अनुवादेपि अत्र षष्ठीस्थानयोग इति परिभाषायाः प्रवृत्तिः अङ्गीक्रियते एव तदानीमेव सूत्रार्थः उदाहरणं च सिद्ध्यति अतः विधौ परिभाषोपतिष्ठते नानुवादे इति वक्तुं नैव शक्यते एवं स्थिते अत्र प्रसङ्गात् परिभाषेन्दुशेखरस्थानां पङ्क्तीनां किञ्चिदेव परिशीलनं क्रियते उदीच न विधौ परिभाषोपतिष्ठते नानुवादे इति परिभाषाव्याख्यावसरे श्रीमद्भिः नागेशोपाध्यायैः याः पङ्क्तयः तत्र लिखिताः तासाम् इदानीम् एकवारं तत्र दर्शनं भवति उदीचामातस्थाने इति सूत्रे स्थाने ग्रहणम् अस्याः लिङ्गम् अस्याः इत्युक्ते
विधौ परिभाषोपतिष्ठते नानुवादे इति परिभाषायाः लिङ्गनामज्ञापकम् इत्यर्थः। अन्यथा षष्ठी स्थाने योगा इति परिभाषया एव तल्लाभे तद्वैयर्थ्यं स्पष्टमेव। एतावत् षष्ठी स्थाने योगा इत्यस्मादेव सूत्रात् स्थाने इत्यर्थे लब्धे सति उदीचाम् आतस्थाने एकपूर्वायाः इति सूत्रे स्थाने ग्रहणं व्यर्थं सत् इमां परिभाषां ज्ञापयति। इदं विधौ परिभाषोपतिष्ठते नानुवादे इति। नाम प्राचीनाः एवं रीत्या वदन्ति। तन्न उदात्तस्वरितयोर्यण इत्यादौ शङसम्प्रसारणम् इति सूत्रभाष्योक्तरीत्या अल्लोपोनः इत्यादौ च एतस्याः व्यभिचरितत्वात्। नाम अनुवादेपि परिभाषा षष्ठी स्थाने परिभाषा प्रवर्तते इति तत्र ज्ञायते। किञ्च भाष्य अनुक्तत्वात् च विधौ परिभाषोपतिष्ठते नानुवादे इति परिभाषा अयं नियमः भाष्ये कुत्रापि नास्ति। एवमेव अकृतयः पाणिनीयाः इति परिभाषायाख्यावसरेपि नागेशोपाध्यायः लिखन्ति इयं परिभाषा भाष्ये नोपलभ्यते इति। तद्वदत्रापि स्थानिसम्बन्धः न परिभाषालभ्यः इत्यर्थस्य षष्ठी स्थाने इति सूत्रे भाष्ये स्पष्टम् उक्तत्वेन त्वदुक्तज्ञापक असम्भवाच्च। नाम प्राचीनैः यत् ज्ञापकत्वमुक्तं किमिति उदीचामातस्थाने इत्यादि सूत्रे आतः इति षष्ठ्यन्तत्वादेव सिद्धि। नाम षष्ठ्यन्तं तेन षष्ठी स्थाने इति सूत्रादेव स्थाने ग्रहणे लब्धे सति पुनः अस्मिन् सूत्रे स्थाने ग्रहणं व्यर्थं सत् इमां परिभाषां ज्ञापयति इति तत्र ज्ञापकत्वं यदुक्तं तदसम्भवाच्च। तर्हि अस्मिन् सूत्रे स्थाने ग्रहणं किमर्थम् इति चेत् तत्र स्थाने ग्रहणं तु स्पष्टार्थमेव। स्पष्टार्थम् इत्युक्ते अनावश्यकम् इत्येव अर्थः। एवं स्थिते स्थाने ग्रहणं किमर्थम् इत्युक्ते रीतिद्वयं। प्राचीनानां मते स्थाने ग्रहणं व्यर्थं सत् विधौ परिभाषोपतिष्ठते नानुवादे इति परिभाषां ज्ञापयति इति प्रतिपादितं। तच्च नाङ्गीकृतं नागेशोपाध्यायैः। तर्हि तत्र स्थाने ग्रहणं स्पष्टार्थमेव इति भणितम्। एवं स्थिते आतः इति पदं किमर्थम् अस्मिन् सूत्रे उदीचाम् आतः स्थानैकपूर्वायाः इति प्रश्नः। न इत्यनुवृत्तावपि निषेधविकल्पे विधिविकल्पस्य फलितत्वात् आह इद्वा स्यात् इति। आदः किम् इति उदीचां यकपूर्वायाः इत्येव अस्तु। यकपूर्वस्त्रीबोधक अकारस्य इत्यर्थः। साङ्गाश्यके च नातिप्रसङ्गः प्रत्यय अवयवत्वेन अकारस्य स्त्रीबोधकत्वाभावात् इति प्रश्नः। इदानीम् अत्रत्यानां पङ्क्तीनां विवरणं दीयते। अत्र सूत्रे उदीचामातस्थानिकपूर्व इति सूत्रे न यासयोः इत्यस्मात् सूत्रात् न इति पदम् अनुवर्तते इति पूर्वमुक्तम्। सूत्रे अस्मिन् उदीचाम् इति पदं च श्रूयते। तेन अर्थः कः भवति? उदीचां मते प्रत्ययस्थात् कात् पूर्वस्यात् इदाप्यसुपः इति सूत्रेण प्राप्तम् इत्वं न। जाग्रते श्रूयताम्। उदीचां मते इत्वं न इत्युक्ते निषेधस्य विकल्पः। निषेधविकल्पे विधिविकल्पपर्यवसानम्। अत एव इत्वं वा न इति नोक्तम्। इत्वं वा स्यात् इत्युक्ते फलितार्थकथनम् इति पूर्वमुक्तम्। अतः अत्र इत् वा न स्यात् इत्युक्तेव इत् वा स्यात् इत्युक्तेव अर्थस्तु समान एव इति भवतु। सम्प्रति अत्र प्रश्नः भवति अस्मिन् सूत्रे आतः इति पदं मास्तु।
तर्हि सूत्रं कथं भवेत्? उदीचां यकपूर्वायाः इत्येव भवतु। अत्र कदाचित् शङ्का भवति, भोः सूत्रमस्ति उदीचाम् आतः स्थाने यकपूर्वायाः इति। इदानीं प्रश्नः कथं क्रियते? आतः इति मास्तु, तर्हि सूत्रं कथं भवेत्? उदीचां स्थाने यकपूर्वायाः इति किल भवेत्। किन्तु भवद्भिः किमुच्यते? उदीचां यकपूर्वायाः इति भवतु इति। तर्हि स्थाने इति पदं भवता न निर्दिष्टम् इति चेत् पूर्वमुक्तम् अत्र स्थाने ग्रहणं स्पष्टार्थम् इति। तत्रापि व्याख्या कृता, स्पष्टार्थं नाम अनावश्यकम् इति। अतः तन्मनसि निधाय अत्र प्रश्नः क्रियते, अस्मिन् सूत्रे आतः इति पदं मास्तु, उदीचां यकपूर्वायाः इत्येव भवतु। भोः तथा उच्यते चेत् नाम आतः इति पदस्य अभावे साङ्काश्यके नाम साङ्काश्यके इति पदे दोषः आयाति इति न। कुतः? तत्र किञ्चित् प्रक्रियां द्रक्ष्यामः। सङ्काशेन निर्वृत्तं नगरं, सङ्काशः इति कश्चन पुरुषः, तेन निर्वृत्तं नगरं नाम निर्मितं नगरम् इत्यस्मिन् अर्थे वै छण् कढ इत्यादिना सूत्रेण तत्र सङ्काशादित्वात् ण्यप्रत्ययः विधीयते। नाम तस्मिन् सूत्रे गणाः केचन सन्ति, तेषु गणेषु अयमपि एकः गणः सङ्काशादिगणः इति। अतः ण्यप्रत्ययः क्रियते, नाम सङ्काशेन निर्वृत्तं नगरम् इत्यस्मिन् अर्थे ण्यप्रत्ययः क्रियते। सङ्काश य नाम नकारस्य चुडु इति संज्ञा, तस्य लोपः। इदानीं प्रत्ययस्य ण्य इति प्रत्ययस्य णित्वात् तद्धितेष्वचामादेः इति सूत्रेण आदिवृद्धौ साङ्काश्य इति जातं। कोऽर्थः? सङ्काश इत्याख्येन पुरुषेण निर्वृत्तं नगरं साङ्काश्यं भवतु, साङ्काश्य इति प्रातिपदिकम्। ततः तस्मात् प्रातिपदिकात् धन्वयोपधातु वुञ् इति सूत्रेण वुञ् प्रत्ययः क्रियते भवार्थे। तथा च किं जातं? नाम साङ्काश्य वुञ् युवोरनाकौ इति सूत्रेण वु स्थाने अकादेशः भवति, साङ्काश्य अक यस्य इति च तत्र अकारलोपे साङ्काश्यक साङ्काश्यक इति। अत्र अयं वुञ् प्रत्ययः किञ्चित् जाग्रतया विलोक्यताम्। साङ्काश्य नगरभवां स्त्रियम् आह, एतत् किं जातं? साङ्काश्यक इति दा जातं, विशिष्टात् स्त्रियां टा प्रत्ययः क्रियते। अतः नाम साङ्काश्यनगरभवां स्त्रियम् आह, अतः अकारस्य वैकल्पिक इत्वापत्तिः। अत्रापि अकारस्य स्थाने प्रकृतसूत्रेण यथा आर्यका आर्यिका इत्यत्र जातं, चटकका चटकिका इत्यत्र विकल्पेन इत्वं प्रवृत्तं प्रकृतसूत्रानुसारेण, तद्रीत्या अत्रापि वैकल्पिकम् इत्वं प्राप्नोति। तन्निवृत्तये आतः इत्युक्ते तु अयम् अकारः यः वर्तते आकारस्थानिकः नास्ति इति हेतोः अत्र प्रकृतसूत्रं न प्रवर्तते, तेन इत्वस्य वैकल्पिकत्वं नास्ति इति दोषः वार्यते। एतादृशप्रयोजनसिद्ध्यर्थम् अत्र आतः इति पदम् आवश्यकम्। अत्र सिद्धान्तः एवं रीत्या अत्र उच्यते, यथा अयम् अकारः न आकारस्थानिकः एवं स्त्रीप्रत्ययस्थानिकोऽपि न। जाग्रते विलोक्यतां, नाम विशेषणानां सार्थक्यं यत्र कुत्रापि सूत्रे कदा भवति इत्युक्ते इतराणि सर्वाणि निमित्तानि तत्र भवन्त्येव, किन्तु कस्यचन नाम एकस्य निमित्तस्य अभावादेव सूत्रं न प्रवर्तते इति एकविशेषणाभावप्रयुक्तं तत्तत्कार्यं भवति। प्रकृते किं जातं? भवद्भिः किमुक्तम्? अयम् अकारः आकारस्थानिकः नास्ति, सत्यं। तर्हि
स्त्रीप्रत्ययस्थानिकोऽपि नास्ति अतः द्व्यङ्गविकलमेतत् नाम विशेषणद्वय अभावप्रयुक्तमिदम् वैस्थानिकः अक इति समुदायः भवद्भिः किमुच्यते संकाशेन निर्वृत्तं नगरं सांकाश्यम् इति तत्र भवा इत्यस्मिन् अर्थे धन्व योपधात् वै योपध नाम सांकाश्य इति अकारान्तं वर्तते यकारोपधावर्णः अस्ति अत्र भवा या स्त्री इत्यस्मिन् अर्थे वै प्रत्ययः यः कृतः वै स्थाने अक इत्यागतः अयम् अक इत्यत्र अक इति समुदायः स्त्रियं बोधयति न तु केवलम् अकारः एतावत् किं जातमत्र आतः स्थानिकत्वमपि नास्ति एवं स्त्रीप्रत्ययस्थानिकोऽपि नास्ति इति हेतोः द्व्यङ्गविकलमेतत् नाम विशेषणद्वय अभावप्रयुक्तः अयं दोषः स च स्त्रीवाचकः तदवयवभूतः अकारस्तु न स्त्रीत्वबोधकः जागृतिवलोक्यताम् अयं तु वै प्रत्ययः यः आगतः नाम पूर्वमुक्तं सांकाश्यक इत्याख्ये नगरे भवां स्त्रियम् आह एवं वै प्रत्ययः इति स्त्रीवाचकः अत्र वै प्रत्ययः नास्ति शङ्का किन्तु तदवयवभूतः अक इत्यत्र अ इति वर्णस्तु न स्त्रीत्वबोधकः नाम समुदायः स्त्रीत्वबोधकः स्यान्नाम किन्तु अवयवस्तु न अतः वैकल्पिक इत्वस्य न प्रसंग एव भवद्भिः इतरेषु सर्वेषु निमित्तेषु सत्सु केवलम् आतस्थानिकः अकारः नास्ति चेत् तदानीं सांकाश्यक इत्यत्र दोषः प्रदर्शयितुं शक्यते किन्तु अत्र अन्यदपि विशेषणं नास्ति किं तद्विशेषणं स्त्रीप्रत्ययस्थानिक अकारत्वम् इति तु नास्ति इति हेतोः अत द्व्यङ्गविकलमेतत् इति हेतोः अत्र आतः इत्यस्य आवश्यकता नास्ति आतः इति स्पष्टार्थमेव एतावत् किं जातम् अस्मिन् सूत्रे स्थाने ग्रहणं स्पष्टार्थम् इत्युक्तम् आतः इत्यपि स्पष्टार्थमेव तथा च सूत्रं कथं भवति इत्युक्ते पूर्वोक्तया रीत्या उदीचां यकपूर्वायाः तावदेव अनन्तरं स्त्रीप्रत्ययस्य किं यकपूर्वायाः इति स्त्रीलिङ्गनिर्देशः किमर्थः इति प्रश्नः नाम कौमुद्यां स्त्रीप्रत्ययस्य किम् इति प्रश्नः वर्तते भोः अत्र स्त्रीप्रत्ययस्य प्रसङ्गः एव नास्ति किल इति चेत् सूत्रे यकपूर्वायाः इति टाबन्तप्रयोगः कृतः यकपूर्वायः इति स्त्रीलिङ्गनिर्देशः किमर्थः इति प्रष्टुः आशयः अनन्तरं धात्वन्ते इति नाम धात्वन्तयोकोऽस्ति नित्यम् इति उक्तं धात्वन्त यकार ककारपूर्वयोः अकारयोः नित्यं किं नित्यम् इत्वम् इति शेषः इति नागेशोपाध्याय पंक्तयः अत्र प्रश्नः स्त्रियाम् इत्यधिकारः अत्र नास्ति तर्हि स्त्रीप्रत्यय आकारस्य स्थाने जातः इत्यर्थः कथं लभ्यते इति चेत् समाधानमुक्तं यकपूर्वायाः इति स्त्रीलिङ्गनिर्देशेन अयमर्थो लभ्यते अन्यथा यकपूर्वस्य इत्येवं नाम यकपूर्वकस्य अकारस्य इति भवेत् किन्तु यकपूर्वायाः इति कथनेन स्त्रीलिङ्गनिर्देशेन अत्र स्त्रीप्रत्यय आकारस्य स्थाने इत्यर्थो लभ्यते एवं स्थिते स्त्रीप्रत्यय आकारस्य स्थाने जातः यः आकारः कात्पूर्वः इति कथनेन शुभं याति इत्यर्थे शुभं यिका इत्यत्र इदं सूत्रं न प्रवर्तते नाम इत्वं न प्रवर्तते इति नोच्यते भोः शुभं यिका इत्वम् अस्त्येव किन्तु अनेन सूत्रेण वैकल्पिकम् इत्वं न प्रवर्तते प्रत्ययस्थानसूत्रेण नित्यमित्वम् इति कथमत्र प्रक्रिया शुभम् इति मकारान्तः निपातः तत्पूर्वकात् नाम शुभम् इति मान्तनिपातपूर्वकात् या प्रापणे इत्यस्मात् धातोः अन्येभ्योऽपि दृश्यते इति सूत्रेण विच् प्रत्ययः क्रियते
स च सर्वलोपि शुभय्या इति वर्तते। विच्प्रत्ययस्य का आवश्यकता इत्युक्ते स च कृत्प्रत्ययो भवति तेन कृत्तद्धितसमासाश्च इति सूत्रेण शुभय्या इत्यत्र प्रातिसंज्ञा भवति तेन सौज्यस्मड् इत्यादिना सूत्रेण सुप्रत्यये कृते ऋत्वे नाम सकारस्थाने ससजुषोरुः ततः रोः स्थाने करवसाने विसर्जनीयः इति विसर्गे च कृते शुभय्याः इति। अज्ञाता शुभय्याः इत्यस्मिन् अर्थे शुभय्या इत्यस्मात् प्रातिपदिकात् अज्ञाते इति सूत्रेण क प्रत्ययः शुभय्या क केणः इति सूत्रेण ह्रस्वः शुभय्यक पुनः टा प्रत्ययः क्रियते शुभय्यक आ इति। अत्र आकारस्थानिकः अकारः वर्तते जाग्रते श्रूयतां किन्तु अयम् आकारः कीदृशः वर्तते इत्युक्ते या प्रापणे इति धातुस्थः अयम् आकारः तस्य स्थाने अयम् अकारः आगतः न तु स्त्रीप्रत्ययस्य आकारस्य स्थाने जातः अयम् अकारः नास्ति इति हेतोः इदं सूत्रम् अत्र न प्रवर्तते नाम वैकल्पिकमित्वं नास्ति तेन प्रत्ययस्थादित्यादिना सूत्रेण नित्यमेव इत्वम्। अतः अत्र स्त्रीप्रत्ययस्य इति कथनेन स्त्रीप्रत्ययस्य इति किं शुभय्याति इति शुभय्याः अज्ञाता शुभय्या शुभय्यिका इत्येवं रीत्या तत्र कौमुद्याः अयमर्थः वक्तव्यः इति। एवं स्थिते धात्वन्तयकोस्तु नित्यम् इति वार्तिकम्। यश्च कश्च यकौ धातोः अन्तौ धात्वन्तौ धात्वन्तौ च तौ यकौ च धात्वन्तयकौ तयोः धात्वन्तयकोः इति अत्र विग्रहः। नाम अनेन वार्तिकेन किं क्रियते इत्युक्ते प्रकृतसूत्रेण उदीचामातस्थानिकपूर्वाया इति सूत्रेण यत् वैकल्पिकम् इत्थं प्राप्तं धात्वन्तः यः यकारः धात्वन्तः यः ककारः तत्तद् नित्यम् इत्थं भवति इति बोधनार्थम् इदं वार्तिकम्। धातोः अन्ते यत्र यकार ककारौ तत्र तु न इत्वविकल्पः किन्तु नित्यमेव इत्वम्। अत्र उदाहरणद्वयं सुनयिका सुपाकिका इति। आदौ सुनयिका प्रक्रियां पश्यामः। सुष्ठु नयः यस्याः सा सुनया इति। अत्र नयः इत्युक्ते अर्थद्वयं स्वीकर्तुं शक्यते नीतिः इत्यर्थः अथवा विनयः इति वा अर्थः यथेच्छं स्वीक्रियताम्। सुष्ठु नयः यस्याः सा इत्यस्मिन् अर्थे सुनय इति प्रातिपदिकं तत्र बहुव्रीहि समासः टा प्रत्यये सुनया इति। अज्ञाते इति सूत्रेण क प्रत्ययः सुनया क केणः इति सूत्रेण आकारस्य ह्रस्वः सुनयक पुनः टाप् सुनयक आ। इदानीं प्रकृतसूत्रानुसारेण अत्रापि आर्यक आर्यिका इतिवत् अत्रापि वैकल्पिकमित्वं प्राप्तं यकारपूर्वकत्वं वर्तते किन्तु न भवति एतद्वा न वैकल्पिकत्वं न भवति एतद्वार्तिकानुसारेण। वार्तिकारः किमुक्तं धात्वन्ते यः यकारः इदानीं सुनया इत्यत्र यः यकारः श्रूयते अयं कथमागतः इत्युक्ते नी प्रापणे इति धातुः तत्र ईकारस्य स्थाने सार्वधातुकार्धादिकसूत्रेण गुणे एकारे एचो अयवायवः इति सूत्रेण अयादेशे च अयु सोनायु इति जातम्। अतः अयं यकारः धातुसम्बन्धी अस्ति इति हेतोः प्रकृतसूत्रानुसारेण वैकल्पिकमित्वं प्रबाध्य अनेन वार्तिकेन नित्यमित्वं तेन सुनायिका इति एकमेव रूपं भवति। एवमेव सुपाकिका अत्रापि सुष्ठु पाकः यस्याः सा नाम या सुष्ठु पचति इत्यर्थः वक्तव्यः। अत्रापि सुपाक इति प्रातिपदिकम् एवं अज्ञातार्थे वा संज्ञायाम् इत्यर्थे तत्र का इति प्रत्ययः क्रियते टा प्रत्ययः सुपाका क केणः ह्रस्वः सुपाक क
अनन्तरं तत्र समुदाय टा प्रत्ययः क्रियते अत्र अनेन सूत्रेण वैकल्पिकत्वं प्राप्तं किन्तु अयं ककारः धातुसम्बन्धी अस्ति कथं धातुसम्बन्धी डुपचष्पाके इति धातुः पच् तस्मात् घञ् प्रत्ययः क्रियते हलश्च इति यदा घञ् प्रत्ययः पचु इत्यत्र अतुब्धाय सूत्रणुब्धाय हकारस्य ऊर्ध्वो पाच् अनन्तरं चजोः कुघिण्यतोः इति सूत्रेण तत्र चकारसन् कुत्वेन ककारः सम्पन्नः एवञ्च सुपाक् अत्र यः ककारः वर्तते पच् धातुसम्बन्धी अयं ककार इति हेतोः अत्र तु इदं सूत्रं न प्रवर्तते तेन नित्यमेव इत्थं प्रकृतवार्तिकानुसारेण इति एवं स्थिते महाभाष्ये अनया आनुपूर्व्या तत्र नास्ति नाम धात्वन्दयकोऽस्तु नित्यम् इत्यनया आनुपूर्व्या तत्र वचनं नास्ति कथं तर्हि वर्तते इति चेत् यकपूर्वे धात्वन्तप्रतिषेधः इति आनुपूर्व्या वर्तते यकपूर्वे नाम उदीचामातस्थानिकपूर्वायाः इति सूत्रविषये धात्वन्तप्रतिषेधः धातोः अवयवः यः यकारः धातोः अवयवः ककारः तत्र नास्ति इत्येवं रीत्या निषेधः अत्र उक्तः इति वैकल्पिकत्वे निषेधकरीत्या तत्र भाष्य आनुपूर्वे एवं रीत्या श्रूयते अनया रीत्या अस्य वार्तिकस्य अर्थविचारः एवं उदीचामातस्थनिकपूर्वसूत्रार्थविचारश्च सम्पन्नः सम्प्रति एतस्मिन् पाठे विचारिताः अंशाः के सन्ति इति किञ्चिदिव सिंहावलोकन्यायेन पश्यामः उदीचामातस्थानिकपूर्वायाः इति सूत्रस्य लघुव्याख्यानं स्थानग्रहणेन नाम आतस्थाने स्थानग्रहणं वस्तुतः अनावश्यकं किन्तु तद्व्यर्थं सतु विधौ परिभाषोपतिष्ठते नानुवादे इति परिभाषायाः ज्ञापकं भवति इति प्राचीनानां मतं किन्तु नागेशोपाध्यायैः तन्मतस्य निराकरणं तस्याः परिभाषायाः निराकरणम् अतः अस्मिन् सूत्रे स्थाने ग्रहणं स्पष्टार्थं न केवलं स्थाने ग्रहणमेव आतः इत्यपि स्पष्टार्थम् इति एवं प्रतिपदोक्त स्त्री प्रत्यय आकारस्यैव ग्रहणम् इत्यत्र नियमः नास्ति यथा कथञ्चिदपि तत्र स्त्री प्रत्यय अर्थे नाम स्त्रीत्वरूपे अर्थे जातस्य अपि अत्र ग्रहणं भवति एवं यकपूर्वायाः इति कथनेन शुभैयिका इत्यत्र प्रकृतसूत्रस्य अप्रवृत्तिः अन्ते धात्वन्तयकोऽस्तु नित्यम् इति वार्तिकविचारः इत्येते अंशाः अस्मिन् पाठे विस्तरेण चर्चिताः इति शम्।